ऋतुवो जलदस्यामाः सार्ङ्गज्याघातकर्कशाः त्रैलोक्यमण्डपस्तम्भाः चत्वारो हरिबाहवः। काव्यप्रकाशस्य तृतीये उल्लासे अर्थव्यंजकता विचारिता। तत्र अर्थव्यंजकतायां यह सहकारी वर्गः वर्तते स सोदाहरणं मम्मटेन निरूप्यते। तत्र पूर्वं दृष्टं यत् कालवैशिष्ट्यात् अर्थे व्यंजकता कथं भवति। तत्र कारिकायाम् आदिपदं प्रयुक्तं। तत्र आदिपदेन किं ग्राह्यम् इति उच्यते आदिग्रहणात् चेष्टादेः। चेष्टादीनां वैशिष्ट्यादपि अर्थे व्यंजकता भवति। आर्थी व्यंजना भवति। अत्र चेष्टा शारीरिक क्रिया वर्तते। शरीरस्य क्रियाविशेषः चेष्टा। तस्याः वैशिष्ट्येनापि व्यंजकता भवति। एवं चेष्टा शब्देन आंगिकः अभिनयः ग्रहीतुं शक्यते। आंगिकेन अभिनयेन अर्थे व्यंजकता भवति। आदिपदेन यत्र वाचिकस्य सात्विकस्य आहार्यस्य चापि अभिनयस्य संग्रहः भवति। एतदेव द्विवरण टीकायां प्रोक्तम्। चेष्टादेः इत्यादि पदात् आंगिकस्येव वाचिक सात्विकाहार्यानाम् अपि अभिनयानां परिग्रहः। एवं चतुर्विधाभिनयस्य वैशिष्ट्येनापि अर्थे व्यंजकता भवति। तत्र चेष्टायाः वैशिष्ट्येन यत्र अर्थव्यंजकता भवति तस्य उदाहरणं दीयते। तत्र चेष्टाया यथा द्वारोपान्तनिरन्तरे मयितया सौन्दर्यसारश्रिया प्रोल्लास्योरुयुगं परस्परसमा सक्तं समासादितम् आनीतं पुरतः शिरोंशुकमधः क्षिप्ते चले लोचने वाचस्तत्र निवारितं प्रसरणं संकोचिते दोर्लते। अस्मिन् पद्ये चेष्टा वैशिष्ट्यात् अर्थे व्यंजकता वर्तते। चेष्टा च अत्र शरीरगतः क्रियाविशेषः। अत्र
कश्चन नायकः स्वसखायं प्रति स्वसखं प्रति स्वकीयं सखायं प्रति कथयति स वदति यत् यदा अहं नायिकायाः द्वारसमीपं गतवान् तदा नायिकया किं किं कृतं नायिकायाः काः काः चेष्टाः जाताः इति त्वं शृणु। एवं नायकः स्वसखं प्रति स्वकीयं मित्रं प्रति वदति। स कथयति द्वारोपान्तनिरन्तरे मयि द्वारोपान्तनिरन्तरे सति द्वारं यत् वर्तते गृहस्य तस्य द्वारस्य उपान्तः द्वारसमीपदेशः यः वर्तते तत्र निरन्तरे मयिष्यति। यदा अहं द्वारसमीपदेशं गतवान् इति अर्थः। द्वारसमीपदेशेन यदा अहं निरन्तरः जातः अंतरात् व्यवधानात् निष्क्रान्तः जातः अव्यवहितः जातः यदा अहं द्वारदेशं प्राप्तवान् तदा तया नायिकया किं कृतम् इति। अत्र उपान्त शब्दस्य शाखापरत्वेनापि व्याख्यानं लभ्यते। तर्हि द्वारस्य उपान्तयोः शाखयोः द्वारस्य कपाटे ये भवतः कपाटद्वयम् एव द्वारस्य शाखाद्वयं वर्तते। अतः द्वारस्य उपान्तयोः शाखयोः कपाटयोः निरन्तरे मध्यवर्तिनी मया सती तया नायिकया किं कृतम् एतदपि व्याख्यानं वर्तते। द्वारसमीपदेशं यदा अहं गतवान् इति तात्पर्यम् अस्ति। तदा तया नायिकया किं किं कृतं, सा नायिका कीदृशी अस्ति सौन्दर्य सारस्रिया। तत्र सौन्दर्य सारात् प्रधान सौन्दर्यात् श्रीः शोभा यस्याः वर्तते सा अथवा सौन्दर्याणां सारभूतं वर्तते सौन्दर्यं यस्याः सा। श्री शब्दस्य अर्थः सौन्दर्यं। तो सौन्दर्याणां वा सारं वर्तते श्रीः सौन्दर्यं यस्याः सा, अर्थात निरतिशय सुंदर्या
तया नायिकया किं कृतं तर्हि ऊरुयुगं प्रोल्लास्य ऊरुयुगं सख्युगलं जंघायुगलं प्रकर्षेण उल्लास्य प्रसार्य परस्परम आसक्तं संबद्धम अन्योन्य संलग्नं समासादितं कृतम् इति तात्पर्यं वर्तते। नायिका स्वकीयम् ऊरुयुगं प्रसारितवती पुनश्च प्रसार्य तद ऊरुयुगं परस्परं संयोजितवती। एवं यदा अहं द्वारसमीपदेशं गतवान् तदा निरतिशय सौन्दर्यवत्याः तया नायिकया ऊरुयुगं प्रोल्लास्य प्रसार्य पुनः संयोजितम्। एवं नायिकायाः अत्र एका चेष्टा वर्तते, सा चेष्टा वर्तते ऊरुयुगस्य पूर्वं प्रसारणं पुनश्च ऊरुयुगस्य संयोजनम्। एवं प्रसारणं संयोजनम् इति चेष्टाद्वयं जातम्। प्रसारणपूर्वकम् ऊरुयुगस्य संयोजनम् इति तात्पर्यं वर्तते। ततः पुनः नायिकया किं कृतम् आनीतं पुरतः शिरोंशुकं शीर्षः अंशुकं यत् वर्तते अवगुण्ठनं तत् पुरतः अग्रे मुखस्य अग्रे आनीतम्। एवं शिरोंशुकस्य पुरः आनयनम् इति नायिकायाः चेष्टा अस्ति। पुनः चले लोचने अधः क्षिप्ते लोचनयोः चाञ्चल्यम् जातम्। एवं चंचले लोचने तया अधः प्रदेशे क्षिप्तं संचारितम्। सा स्वकीयं चंचलं लोचन युगम अधः प्रक्षिप्तवती। चंचलेन लोचन युगेन सा अधः दृष्टवती इति चेष्टात्र अस्ति। पुनः वाचस्तत्र निवारितं प्रसरणं तया वाचः वाण्याः प्रसरणं निवारितं प्रसरणं निषिद्धम्। सा तूष्णीं बभूव। तत्र याः अन्याः सख्यः आसन् अन्यः वा कश्चन आसीत् तैः वा सह वार्तालापः संवादः तया निषिद्धः। सा तूष्णीं बभूव। एवं तूष्णीं भवनम् इति अपि चेष्टा वर्तते। पुनश्च
संकोचिते दोर्लते लता सदृशौ यौ भुजौ तौ भुजौ संकोचिते एवं भुजजुगुलस्य संकोचः कृतः। एवं अस्य पद्यस्य वाच्यार्थः भवति यत् यदा अहं द्वारस्य समीपदेशं गतवान् अथवा द्वारकपाटयोः मध्ये गतवान् तदा तया सुंदर्या नाना चेष्टाः कृताः। तत्र प्रथमा चेष्टा वर्तते ऊरुयुगस्य प्रोल्लासनं प्रसारणम्। द्वितीया चेष्टा वर्तते ऊरुयुगस्य पुनः संयोजनम्। तृतीया चेष्टा वर्तते शिरोंशुकस्य पुरः आनयनम्। एवं चतुर्थी चेष्टा वर्तते चंचलयोः लोचनयोः अधः प्रक्षेपणम्। पंचमी चेष्टा वर्तते वाचः निवारणम् तूष्णीं भावः। पुनः अंतिमा चेष्टा वर्तते भुजजुगुलस्य संकोचः। अत्र शब्दैः प्रतिपाद्याः एताः चेष्टाः सन्ति। एषां चेष्टा विशेषाणां वैशिष्ट्यात् अत्र किं व्यज्यते तर्हि मम्मटेन उच्यते अत्र चेष्टया प्रच्छन्नकान्त विषयः आकूत विशेषो ध्वन्यते। अत्र नायिकायाः आकूत विशेषः कश्चन अभिप्राय विशेषः। अभिप्राय विशेषः नायिकायाः व्यज्यते। तत्र अभिप्रायस्य विषयः कः अस्ति? अभिप्रायः कं प्रति ध्वन्यते? प्रच्छन्न कांत विषयः। तत्र कश्चन यः वक्ता नायकः वर्तते स एव वदति यत् अहं प्रच्छन्नः सन् तत्र द्वारदेश समीपं प्राप्तवान् तदा तया नायिकया एतत् कृतम्। अतः प्रच्छन्नः यः वर्तते कान्तः तद विषयः तं प्रति नायिकायाः आकूत विशेषः अभिप्राय विशेषः अत्र व्यञ्जनया प्रतिपाद्यते। तत्र कः अभिप्रायः वर्तते? तत्र टीकाकाराः केचन लिखन्ति यत् संभोग संचारी भावाः अत्र ध्वन्यन्ते व्यज्यन्ते। विवरण टीकाकारः कथयति आकूत विशेष इति
व्यभिचारी विशेषः लज्जादि स्वरूपः इत्यर्थः। तत्र कः व्यभिचारी भावः अत्र ध्वन्यते इति प्रतिपाद्यते। नायिका ऊरुयुगलं प्रोल्लासितवती प्रसारितवती एतेन गम्यते यत् सा मम समीपम् आगन्तुम् इच्छति। द्वारात् बहिर्गमनं तया प्रारब्धम्। ऊरुजुगलप्रोल्लासनेन बहिर्गमनोपक्रमः अत्र द्योत्यते कि सा नायिका बहिर्गन्तुम् इच्छति, नायक समीपं गन्तुम् इच्छति। किन्तु ऊरुजुगलस्य पुनः संयोजनं कृतम्। अनेन द्वारस्य अवरोधे सति गमन निवृत्तिः जाता। एवं आभ्यां चेष्टाभ्याम् अत्र नायिकायां लज्जा व्यज्यते एवं च धृतिः व्यज्यते। पुनः शीर्षः अंशुकस्य पुरतः आनयनेनापि लज्जा एव प्रतीयते। लोचनयोः अधः प्रक्षेपेण अत्र शंका व्यज्यते। नयनयोः यत् चलत्वं वर्तते चाञ्चल्यं तेन औत्सुक्यम् अत्र प्रतिपाद्यते। वाक् प्रसरण निवारणेन दोर्लता संकोचेन च लीला विशेषः ध्वन्यते। एवं संचारी भावः इव आकूत विशेषः वर्तते इति विवरणकारस्य अत्र मतं वर्तते। किन्तु अन्ये टीकाकाराः अत्र व्यङ्ग्यान्तरं प्रतिपादयन्ति। यथा ऊरुयुगस्य प्रोल्लासनेन पुनश्च संयोजनेन व्यज्यते स्पृष्टक नामकम् आलिंगनम्। तत्र स्पृष्टकम् आलिंगनं सा चिकीर्षति इति ध्वन्यते। स्पृष्टकम् आलिंगनं तत्र किं भवति तर्हि उच्यते सम्मुखम् आगतायाः नायिकायाः केनचित् व्याजेन केनचित् गात्रेण गात्रस्य स्पर्शनं स्पृष्टकं वर्तते। सम्मुखागतायां प्रयोज्यायाम् अन्यापदेशेन गच्छतः गात्रेण गात्रस्य स्पर्शनं स्पृष्टकम्। व्याजेन नायक गात्रस्य
नायिका गात्रस्य वा स्पर्शः यः वर्तते तत् स्पृष्टकम् आलिंगनं भवति इति ऊरुजुगस्य प्रोल्लासनेन तत्समायोजनेन च ध्वन्यते इति प्रतिपादयन्ति। पुनः शिरोंशुकस्य अधः आनयनेन प्रतीयते यत् नायिका तं नायकं सूचयति त्वं गूढ़म् आगच्छ। यथा अवगुण्ठनेन मदीयं मुखं गूढ़ं वर्तते तथैव त्वया गूढ़ं यथा स्यात् तथा आगन्तव्यं, प्रच्छन्नं यथा स्यात् तथा आगन्तव्यं मम समीपं, येन कश्चित् अन्यः न जानीयात् इति शिरोंशुकस्य पुरतः आनयनेन व्यज्यते। चंचलयोः नेत्रयोः अधः प्रक्षेपणेन अधः करणेन व्यज्यते यत्त्वं सूर्यास्त समये आगच्छ, सायं आगच्छ। सूर्यास्त समयः संकेत कालः वर्तते। यतो हि नेत्रस्य उपमा कमलेन दीयते, तत्र नयनरूपयोः कमलयोः अधः प्रक्षेपः कृतः, अर्थात नयनयोः संकोचः जातः। कमलस्य संकोचः सायंकाले प्रसिद्धः वर्तते, अतः सूर्यास्तमयः कालः तत्र संकेत कालः वर्तते तव इति व्यज्यते। पुनः नायिकया स्ववचनस्य प्रसरणं निवारितं, तो वाचः प्रसरणस्य निवारणेन अर्थात मुखमुद्रणेन अत्र प्रतीयते यत् तस्मिन् काले आगन्तव्यं यदा कश्चन शब्दः न भवति, सर्वे शान्ताः तत्र निद्रालीनाः भवेयुः। तस्मिन् काले त्वया आगन्तव्यं, विजने समये विजने स्थाने आगन्तव्यम्। अतः कोलाहलरहिते काले कोलाहलरहितं यथा स्यात् तथा आगन्तव्यम्, एवं न आगन्तव्यम् यत् किमपि त्वं वदन् भवेः। अतः इति व्यज्यते। भुजलतयोः संकोचेन एतद् ज्ञाप्यते यत् यदा त्वम् एवम् आगमिष्यसि तदा पारितोषिक रूपेण तव अहम् आलिंगनं करोमि, आलिंगनं दास्यामि
इति एवं चेष्टा वैशिष्ट्येन शब्द प्रतिपाद्यस्य अत्र चेष्टादि रूपस्य वाच्यस्य अत्र व्यंजकता वर्तते। इत्थं चेष्टा वैशिष्ट्यात् अर्थ व्यंजकतायाः उदाहरणम् अत्र दत्तम्। यह वक्तृ वैशिष्ट्यात् बोधव्य वैशिष्ट्यात् एवं क्रमेण अर्थस्य व्यंजकताया उदाहरिता, तत्र सर्वत्र उदाहरणे केवलस्य एकस्यैव वैशिष्ट्यं नास्ति, तत्र अन्यानि अपि वैशिष्ट्यानि सन्ति। यथा गुरुजन परवश प्रिय इत्यत्र वक्तुः वैशिष्ट्यं वर्तते, बोधव्यस्य वैशिष्ट्यम् एवं कालस्यापि वैशिष्ट्यम् एवं अनुल्लंघनीया ज्ञत्वरूपस्य वाच्यस्यापि वैशिष्ट्यं वर्तते। यतो हि अतिपृथुलं जलकुंभं गृहीत्वा समागतास्मि सखि त्वरितम् इत्यत्र एवं गुरुजन परवश प्रिय, तो गुरुजन परवश प्रिय इत्यत्र काकोः वक्तुः बोद्धव्यस्य कालस्य च वैशिष्ट्यम् अस्ति। तर्हि प्रश्नः भवति, द्वित्राणि एव उदाहरणानि देयानि, तत्र कथम् एकैकम् उदाहरणं प्रदर्शितम्, एकस्मिन्नेव उदाहरणे अनेकेषां वैशिष्ट्यस्य उदाहरणत्वं संभवति। तदर्थम् उच्यते, यतो हि अर्थव्यंजकतायाः अवसरः अस्ति, यत्र प्रसंगः वर्तते, अवसरः अस्ति, तो बोध्रीणां तत्र निराकांक्षा प्रतिपत्तिः भवेत् कि प्राधान्येन यत्र वक्तृवैशिष्ट्यस्य एतत् उदाहरणं वर्तते, प्राधान्येन एतत् उदाहरणं बोधव्य वैशिष्ट्यस्य वर्तते, एतत् बोधयितुं पृथक् पृथक् रूपेण उदाहरणम् अत्र दत्तम्। तदेव अग्रे उच्यते, निराकांक्ष प्रतिपत्तये प्राप्तावसरतया च पुनः पुनः उदाह्रियते। बोध्रीणां प्रतिपत्तिः निराकांक्षा भवेत्। यत् एतत् पद्यं वक्तृवैशिष्ट्यस्य वर्तते उदाहरणम्, एतत्तु बोधव्यवैशिष्ट्यस्य, अतएव पृथक् पृथक् पुनः पुनः उदाहरणं दत्तम्। एवं अवसरः अपि अर्थव्यंजकतायाः अस्ति, अतः विस्तरः यत्र न संगनीयः, यतो हि यस्य अवसरः भवति स विषयः तत्र निरूपणीयः एव। एवं वक्त्रादयः ये भवन्ति, तेषां मध्ये क्वचित् द्वयोः वैशिष्ट्यं भवति, केषाञ्चित् त्रयाणां वैशिष्ट्यं भवति। तर्हि मम्मटः प्रतिपादयति
यत वक्त्रादीनां मिथ संयोगे एवं द्विकादि भेदेन पुनः स्वयं उदाहरणीयम् अस्ति एवं तत्र उदाहृतेषु अपि अन्य वैशिष्ट्यस्यापि उदाहरणत्वं गवेषयितुं शक्यते। तत्र वक्तुः बोद्धव्यस्य च वैशिष्ट्यात् अर्थस्य व्यञ्जकत्वम् अत्ता यत्थ निमज्जयि श्वश्रुरत्र निमज्जति इत्यादि पद्यम् तत्र वर्तते। इत्थं वक्त्रादि वैशिष्ट्य सहकारेण अर्थनिष्ठा व्यंजना प्रवर्तते, अर्थोपि व्यंजकः भवति। अर्थः नाम अत्र त्रिविधः वाच्यः लक्ष्यः व्यंग्यश्च। तत्र तृतीये उल्लासे वाच्यस्य अर्थस्य व्यंजकता वक्त्रादि वैशिष्ट्य सहकारेण प्रदर्शिता, किंतु लक्ष्यस्य व्यंजकता कथं भवति, व्यंग्यस्य व्यंजकता कथं भवति, किम् उदाहरणं वर्तते, एतत् स्वयमेव गवेषणीयम्। तो अनेन क्रमेण लक्ष्य व्यंग्ययोश्च व्यंजकत्वम् उदाहार्यम् इति ग्रन्थस्य पंक्तिः वर्तते। द्वितीयोल्लासस्य प्रारम्भे स्वयमेव उदाहरणं प्रदर्शितम्। सर्वेषां प्रायसोऽर्थानां व्यंजकत्वम् अपिष्यते इत्यत्र वाच्यस्य लक्ष्यस्य व्यंग्यस्य च व्यंजकत्वम् उदाहृतम्। अत्र पुनः कथनस्य अभिप्रायः वर्तते, यथा वक्त्रादि वैशिष्ट्येन वाच्यस्य व्यंजकतायाः पृथक् पृथक् उदाहरणानि अत्र प्रदर्शितानि, तथैव लक्ष्यस्यापि वक्त्रादि वैशिष्ट्येन पृथक् पृथक् उदाहरणानि गवेषणीयानि एवं व्यंग्यस्यापि वक्त्रादि वैशिष्ट्येन यानि उदाहरणानि सन्ति व्यंग्यस्य व्यंजकतायाः तानि अपि अन्वेषणीयानि इति उक्तम्। अन्ते उच्यते तत्र अग्रिमः यः ग्रन्थः वर्तते तत्र शंका भवति। ततः पूर्वं यदि अर्थनिष्ठा व्यंजकता भवति तर्हि अर्थमात्रे एव काव्यत्वं स्यात्। पूर्वं तु शब्दार्थयोः काव्यत्वम् उक्तम्। तर्हि यदि अर्थस्यैव केवलस्य व्यंजकत्वं तर्हि शब्दस्य अत्र अनुपयोगात् अत्र शब्दार्थोभय स्वरूपं काव्यं शब्दार्थ युगलत्व रूपं काव्यत्वं कथं स्यात् इति प्रश्ने सति समाधानम् उच्यते। शब्द प्रमाण वेद्योर्थो व्यनक्त्यर्थान्तरं यतः अर्थस्य व्यंजकत्वे तत् शब्दस्य सहकारिता। अर्थः
यत्र व्यंजकः तत्र शब्दः सहकारी भवति। शब्देपि व्यंजकत्वं भवति, किन्तु प्राधान्येन व्यंजकत्वं अर्थे भवति। तो अर्थस्य व्यंजकत्वे सति शब्दस्यापि सहकारिता वर्तते। कथम? यस्मात् कारणात् स एव अर्थः व्यंजकः भवति, यः शब्दरूपेणैव प्रमाणेन वेद्यः भवति। शब्दोपस्थाप्यत्वं यस्मिन् अर्थे भवति, शब्द प्रमाण बोध्यत्वं यस्मिन् अर्थे भवति, स एव अर्थः अर्थान्तरं व्यनक्ति। अतः अर्थस्य अर्थांतर व्यंजने शब्दस्य अपेक्षा वर्तते। यावद् अर्थे शब्द प्रमाण बोध्यत्वं न स्यात् तावत् अर्थे अर्थांतरस्य व्यंजकत्वं न संभवति। अतः अर्थस्य व्यंजकत्वे सति शब्दस्य अपि सहकारिता तत्र वर्तते। यत्र तु शब्दः पर्याय परिवर्तनं सहते तत्र तु अर्थस्यैव व्यंजकता प्राधान्येन स्वीक्रियते। किंतु शब्दः यदा पर्याय परिवर्तनं न सहते तदा तत्र शब्दस्यैव व्यंजकता स्वीक्रियते। यथा शब्दशक्त्युद्भव स्थले नानार्थकः शब्दः प्रयुज्यते। देवः, तो देव शब्दस्य स्थाने यदि सुर शब्दः प्रतिपाद्यते तर्हि तत्र देवता रूपः एव अर्थः ग्रहीतुं शक्यते, न तु युष्मदर्थ राजादि रूपः अर्थः ग्रहीतुं शक्यते। अनेन सिद्धं प्रत्यक्षादि प्रमाणेन बोधितः यः अर्थः भवति स व्यंजकः न भवति। यतोहि कामी मिथुनम यदि प्रत्यक्ष दृष्टं भवति तर्हि तयोः कामिनोः चेष्टया अनुमिता या भवति कामिनिष्ठा लोके रतिः तत्र रतौ आस्वादस्य उदयः न भवति। एवं प्रत्यक्ष दृष्टं वस्तु प्रत्यक्षादि प्रमाण बोध्यम वस्तु व्यंजकः न स्वीक्रियते। एवं अर्थस्य अर्थांतर व्यंजकत्वे शब्दस्य अपेक्षा भवति। अतः केवलस्य अर्थस्यैव व्यंजकता इति वक्तुं न शक्यते। यत्र शब्दः प्राधान्येन व्यंजकः तत्र अर्थः सहकारी भवति। यतोहि काव्ये शब्दः स्ववाच्यार्थम् अप्रतिपाद्य अर्थांतर बोधने क्षमः न भवति। अतः शब्दस्यापि अर्थांतर व्यंजकत्वे स्वार्थस्य अपेक्षा भवति। एवं अर्थस्यापि अर्थांतर व्यंजकत्वे शब्दस्य अपेक्षा भवति। अतः उभयोः काव्यत्वं स्वीक्रियते। तदेव एतत् उक्तं शब्देति न हि प्रमाणांतर वेद्यः अर्थः व्यंजकः भवति।
अन्येन प्रमाणेन यह विद्यः ज्ञेयः अर्थः स व्यञ्जकः न भवति इति। इत्थं द्वितीये तृतीये च उल्लासे शब्दार्थयोः स्वरूपं निर्णीतम्। प्रथमे उल्लासे काव्यलक्षणं यत् प्रत्तं तददोषौ शब्दार्थौ सगुणौ अनलंकृति पुनः क्वापि अत्र शब्दार्थो इति यत् पदं वर्तते तदर्थः उल्लासद्वये अत्र विचारितः। एवं अत्र साहित्यशास्त्रे शब्दः त्रिविधः वाचकः लक्षकः व्यञ्जकश्च अर्थोऽपि त्रिविधः वाच्यः लक्ष्यः व्यङ्ग्यश्च एवं व्यापारः अपि त्रिविधः अभिधा लक्षणा व्यञ्जना च। तत्र अभिधा व्यापारस्तु साक्षात् शब्दे भवति, साक्षात् शब्दनिष्ठा स वर्तते। लक्षणा व्यापारः यः वर्तते स तु शब्दे आरोपितः वर्तते। एवं शब्दस्यैव द्वौ व्यापारौ, एकः अनारोपितः स्वाभाविकः व्यापारः अभिधा, अपरश्च आरोपितः व्यापारः लक्षणा वर्तते। पुनः व्यञ्जना या वर्तते सापि व्यञ्जना शब्दे साक्षात् स्वीक्रियते। व्यञ्जना आरोपितः व्यापारः नास्ति। तो व्यञ्जना तु शब्दस्य अपि व्यापारः एवं अर्थस्यापि व्यापारः एवं चेष्टादेः अपि व्यापारः इति पंचमोल्लासे बहुधा प्रतिपादितम्। तर्हि व्यञ्जना अभिधा च एतद् व्यापारद्वयं शब्दे साक्षात् भवति, तद्गतः एव व्यापारः। व्यञ्जना अर्थनिष्ठः अपि व्यापारः, लक्षणा तु आरोपितः व्यापारः वर्तते। तत्र वाचकः शब्दः लक्षकश्च शब्दः काव्ये वस्तुतः व्यञ्जकत्वेनैव उपादेयः भवति। अतएव प्रयोजनवत्या एव लक्षणायाः काव्ये अवसरः भवति। यतो हि व्यङ्ग्य सर्वथा व्यङ्ग्यहीनं व्यङ्ग्यरहितं किमपि काव्यं न भवति। इति श्री काव्य प्रकाशे अर्थव्यञ्जकता निर्णयो नाम तृतीयः उल्लासः।